कैलासेश्वर प्रदोषपूजा वर्णनम्। ईश्वर उवाच प्रालेयाचलमिन्दुकुन्दधवलं गोच्चेरफेन प्रभं भस्माभ्यङ्गमनङ्गदेहदहन ज्वालावलीलोचनम्। विष्णुब्रह्ममरुद्गणार्चितपदं ऋग्वेदनादोदयम् वन्देऽहं सकलं कलङ्करहितं स्थाणोर्मुखं पश्चिमम्। गौरं कुङ्कुमपङ्किलं सुतिलकं व्यापाण्डुगण्डस्थलं भुविक्षेपकटाक्षवीक्षणलसत् संस्रस्तकर्णोत्पलं स्निग्धं बिम्बफलाधरं प्रहसितं नीलालकालङ्कृतं वन्दे याजुषवेदनादजनकं वक्त्रं हरस्योत्तरम्। बालार्काग्नितटेत्प्रदीप्तकनकमस्पर्धितेजोरुणं गम्भीरध्वनिसामवेदजनकं ताम्राधरं सुन्दरम्। अर्धेन्दुद्युतिलोलपिङ्गलजटा भारप्रबद्धोरगं वन्दे सिद्धसुरासुरेन्द्रनमितं पूर्वं मुखं शूलिनः। कालाभ्रभ्रमराञ्जनद्युतिनिभं व्यावृत्तपिङ्गेक्षणं कर्णोद्भासितभोगिमस्तकमणि प्रोद्भिन्नदष्ट्राङ्कुरं सर्पप्रोतकपालसूक्तिसकलं व्याकीर्णमाशेखरं वन्दे दक्षिणमीश्वरस्य वदनं चाधर्वणादोदयम्। व्यक्ताव्यक्तनिरूपितं च परमं शुद्धांशसत्त्वाधिकं तस्मादुत्तरतत्त्वमक्षरमिदं ध्येयं सदा योगिभिः। ओङ्कारादिसमस्त्रमन्त्रजनकं सूक्ष्मातिसूक्ष्मपरं ध्यायेत् पञ्चममीश्वरस्य वदनं कव्यापितेजोमयम्। एतानि पञ्चवदनानि महेश्वरस्य ये कीर्तयन्ति मनुजाः सततं प्रभाते गच्छन्ति ते शिवपदं रुचिरैर्विमानैः क्रीडन्ति शङ्करगणैः सततं शिवाग्रे। इत्युक्त्वा निरगात्ततो सुरसरे तीरात्तदान्दोलिरतैर्हारैस्तैरभुजगेश्वरप्रकलितैः रत्नाच्छसत्पादुकः। कैलासेश्वरधाम सुन्दरमः नन्दैकसारास्पदं दृष्ट्वा लिङ्गवरं प्रदोषसमये सम्पूज्य पूजाभरैः। श्रीविश्वेश्वर उग्र उग्रतनुजा रातिप्रिय शङ्कर श्रीकण्ठः खलु साद्रिपक्षदलनस् वाराडसङ्गः शिवः प्राहोत्फुल्लसुरक्तपङ्कजलसद् वक्त्रो भवानीं हरः। पश्येति प्रसभं मदीयमहिमा रम्भैकपूजाभरं
पश्येति प्रसभं मदीयमहिमा रम्भैकपूजाभरम्। ईश्वर उवाच प्रालेयाचलमिन्दुकुन्दधवलं गोच्छेरफेन प्रभम् भस्माभ्यङ्गमनङ्गदेहदहन ज्वालावलीलोचनम्। विष्णुब्रह्ममरुद्गणार्चितपदं ऋग्वेदनादोदयम् वन्देऽहं सकलं कलङ्करहितं स्थाणोर्मुखं पश्चिमम्। गौरं कुङ्कुमपङ्किलं सुतिलकं व्यापाण्डुगण्डस्थलं भुविक्षेपकटाक्षवीक्षणलसत् संस्रस्तकर्णोत्पलं। स्निग्धं बिम्बफलाधरं प्रहसितं नीलालकालङ्कृतं वन्दे याजुषवेदनादजनकं वक्त्रं हरस्योत्तरम्। बालार्काग्नितटित्प्रदीप्तकनक मस्पर्धितेजोरुणं गम्भीरध्वनिसामवेदजनकं ताम्राधरं सुन्दरम्। अर्धेन्दुद्युतिलोलपिङ्गलजटा भारप्रबद्धोरगं वन्दे सिद्धसुरासुरेन्द्रनमितं पूर्वं मुखं शूलिनः। कालाभ्रभ्रमराञ्जनद्युतिनिभं व्यावृत्तपिङ्गेक्षणं कर्णोद्भासितभोगिमस्तकमणि प्रोद्भिन्नदष्ट्राङ्कुरम् सर्पप्रोतकपालसूक्तिसकलं व्याकीर्णमाशेखरं वन्दे दक्षिणमीश्वरस्य वदनं चाधर्वणादोदयम्। व्यक्ताव्यक्तनिरूपितं च परमं शुद्धांशसत्त्वाधिकम् तस्मादुत्तरतत्त्वमक्षरमिदं ध्येयं सदा योगिभिः। ओङ्कारादिसमस्त्रमन्त्रजनकं सूक्ष्मातिसूक्ष्मपरं ध्यायेत् पञ्चममीश्वरस्य वदनं कव्यापितेजोमयम्। एतानि पञ्चवदनानि महेश्वरस्य ये कीर्तयन्ति मनुजाः सततं प्रभाते गच्छन्ति ते शिवपदं रुचिरैर्विमानैः क्रीडन्ति शङ्करगणैः सततं शिवाग्रे। इत्युक्त्वा निरगात्ततो सुरसरे तेरात्तदान्दोलिरतैर्हारैस्तैरभुजगेश्वरप्रकलितैः रत्नाच्छसत्पादुकः कैलासेश्वरधाम सुन्दरमः नन्दैकसारास्पदं दृष्ट्वा लिङ्गवरं प्रदोषसमये सम्पूज्य पूजाभरैः। श्रीविश्वेश्वर उग्र उग्रतनुजा रातिप्रिय शङ्कर श्रीकण्ठः खलु साद्रिपक्षदलनस् वाराडसङ्गः शिवः प्राहोत्फुल्लसुरक्तपङ्कजलसद् वक्त्रो भवानीं हरः। पश्येति प्रसभं मदीयमहिमा
रम्भैकपूजाभरम् पश्येति प्रसभं मदीयमहिमा रम्भैकपूजाभरम्। ईश्वर उवाच प्रालेयाचलमिन्दुकुन्दधवलं गोच्चैरफेन प्रभं भस्माभ्यङ्गमनङ्गदेहदहन ज्वालावलीलोचनम्। विष्णुब्रह्ममरुद्गणार्चितपदं ऋग्वेदनादोदयं वन्देऽहं सकलं कलङ्करहितं स्थाणोर्मुखं पश्चिमम्। गौरं कुङ्कुमपङ्किलं सुतिलकं व्यापाण्डुगण्डस्थलं भुविक्षेपकटाक्षवीक्षणलसत् संस्रस्तकर्णोत्पलं स्निग्धं बिम्बफलाधरं प्रहसितं नीलालकालङ्कृतं वन्दे याजुषवेदनादजनकं वक्त्रं हरस्योत्तरम्। बालार्काग्नितटेत्प्रदीप्तकनक मस्पर्धितेजोरुणं गम्भीरध्वनिसामवेदजनकं ताम्राधरं सुन्दरम्। अर्धेन्दुद्युतिलोलपिङ्गलजटा भारप्रबद्धोरगं वन्दे सिद्धसुरासुरेन्द्रनमितं पूर्वं मुखं शूलिनः। कालाभ्रभ्रमराञ्जनद्युतिनिभं व्यावृत्तपिङ्गेक्षणं कर्णोद्भासितभोगिमस्तकमणि प्रोद्भिन्नदष्ट्राङ्कुरम् सर्पप्रोतकपालसूक्तिसकलं व्याकीर्णमाशेखरं वन्दे दक्षिणमीश्वरस्य वदनं चाधर्वणादोदयम्। व्यक्ताव्यक्तनिरूपितं च परमं शुद्धांशसत्त्वाधिकम् तस्मादुत्तरतत्त्वमक्षरमिदं ध्येयं सदा योगिभिः। ओङ्कारादिसमस्त्रमन्त्रजनकं सूक्ष्मातिसूक्ष्मपरं ध्यायेत् पञ्चममीश्वरस्य वदनं कव्यापितेजोमयम्। एतानि पञ्चवदनानि महेश्वरस्य ये कीर्तयन्ति मनुजाः सततं प्रभाते गच्छन्ति ते शिवपदं रुचिरैर्विमानैः क्रीडन्ति शङ्करगणैः सततं शिवाग्रे। इत्युक्त्वा निरगात्ततो सुरसरे तेरात्तदान्दोलिरतैर्हारैस्तैरभुजगेश्वरप्रकलितैः रत्नाच्छसत्पादुकः कैलासेश्वरधाम सुन्दरमः नन्दैकसारास्पदं दृष्ट्वा लिङ्गवरं प्रदोषसमये सम्पूज्य पूजाभरैः। श्रीविश्वेश्वर उग्र उग्रतनुजा रातिप्रिय शङ्कर श्रीकण्ठः खलु साद्रिपक्षदलनस् वाराडसङ्गः शिवः प्राहोत्फुल्लसुरक्तपङ्कजलसद् वक्त्रो भवानीं हरः
पश्येति प्रसभं मदीयमहिमा रम्भैकपूजाभरम् पश्येति प्रसभं मदीयमहिमा रम्भैकपूजाभरम्। ईश्वर उवाच प्रालेयाचलमिन्दुकुन्दधवलं गोच्चैरफेन प्रभम् भस्माभ्यङ्गमनङ्गदेहदहन ज्वालावलीलोचनम् विष्णुब्रह्ममरुद्गणार्चितपदं ऋग्वेदनादोदयम् वन्देऽहं सकलं कलङ्करहितं स्थाणोर्मुखं पश्चिमम् गौरं कुङ्कुमपङ्किलं सुतिलकं व्यापाण्डुगण्डस्थलं भुविक्षेपकटाक्षवीक्षणलसत् संस्रस्तकर्णोत्पलं स्निग्धं बिम्बफलाधरं प्रहसितं नीलालकालङ्कृतं वन्दे याजुषवेदनादजनकं वक्त्रं हरस्योत्तरम् बालार्काग्नितटेत्प्रदीप्तकनकमस्पर्धितेजोरुणं गम्भीरध्वनिसामवेदजनकं ताम्राधरं सुन्दरम् अर्धेन्दुद्युतिलोलपिङ्गलजटा भारप्रबद्धोरगम् वन्दे सिद्धसुरासुरेन्द्रनमितं पूर्वं मुखं शूलिनः कालाभ्रभ्रमराञ्जनद्युतिनिभं व्यावृत्तपिङ्गेक्षणम् कर्णोद्भासितभोगिमस्तकमणि प्रोद्भिन्नदष्ट्राङ्कुरम् सर्पप्रोतकपालसूक्तिसकलं व्याकीर्णमाशेखरं वन्दे दक्षिणमीश्वरस्य वदनं चाधर्वणादोदयम् व्यक्ताव्यक्तनिरूपितं च परमं शुद्धांशसत्त्वाधिकम् तस्मादुत्तरतत्त्वमक्षरमिदं ध्येयं सदा योगिभिः ओङ्कारादिसमस्त्रमन्त्रजनकं सूक्ष्मातिसूक्ष्मपरम् ध्यायेत् पञ्चममीश्वरस्य वदनं कव्यापितेजोमयम् एतानि पञ्चवदनानि महेश्वरस्य ये कीर्तयन्ति मनुजाः सततं प्रभाते गच्छन्ति ते शिवपदं रुचिरैर्विमानैः क्रीडन्ति शङ्करगणैः सततं शिवाग्रे इत्युक्त्वा निरगात्ततो सुरसरे तेरात्तदान्दोलिरतैर्हारैस्तैरभुजगेश्वरप्रकलितैः रत्नाच्छसत्पादुकः कैलासेश्वरधाम सुन्दरमः नन्दैकसारास्पदं दृष्ट्वा लिङ्गवरं प्रदोषसमये सम्पूज्य पूजाभरैः श्रीविश्वेश्वर उग्र उग्रतनुजा रातिप्रिय शङ्कर श्रीकण्ठः खलु साद्रिपक्षदलनस् वाराडसङ्गः शिवः प्राहोत्फुल्लसुरक्तपङ्कजलसद्
वक्त्रो भवानीं हरः पश्येति प्रसभं मदीयमहिमा रम्भैकपूजाभरम् पश्येति प्रसभं मदीयमहिमा रम्भैकपूजाभरम्। ईश्वर उवाच प्रालेयाचलमिन्दुकुन्दधवलं गोच्चैरफेन प्रभं भस्माभ्यङ्गमनङ्गदेहदहन ज्वालावलीलोचनं विष्णुब्रह्ममरुद्गणार्चितपदं ऋग्वेदनादोदयं वन्देऽहं सकलं कलङ्करहितं स्थाणोर्मुखं पश्चिमं गौरं कुङ्कुमपङ्किलं सुतिलकं व्यापाण्डुगण्डस्थलं भुविक्षेपकटाक्षवीक्षणलसत् संस्रस्तकर्णोत्पलं स्निग्धं बिम्बफलाधरं प्रहसितं नीलालकालङ्कृतं वन्दे याजुषवेदनादजनकं वक्त्रं हरस्योत्तरम् बालार्काग्नितटेत्प्रदीप्तकनकमस्पर्धितेजोरुणं गम्भीरध्वनिसामवेदजनकं ताम्राधरं सुन्दरम् अर्धेन्दुद्युतिलोलपिङ्गलजटा भारप्रबद्धोरगं वन्दे सिद्धसुरासुरेन्द्रनमितं पूर्वं मुखं शूलिनः कालाभ्रभ्रमराञ्जनद्युतिनिभं व्यावृत्तपिङ्गेक्षणं कर्णोद्भासितभोगिमस्तकमणि प्रोद्भिन्नदष्ट्राङ्कुरं सर्पप्रोतकपालसूक्तिसकलं व्याकीर्णमाशेखरं वन्दे दक्षिणमीश्वरस्य वदनं चाधर्वणादोदयम् व्यक्ताव्यक्तनिरूपितं च परमं शुद्धांशसत्त्वाधिकं तस्मादुत्तरतत्त्वमक्षरमिदं ध्येयं सदा योगिभिः ओङ्कारादिसमस्त्रमन्त्रजनकं सूक्ष्मातिसूक्ष्मपरं ध्यायेत् पञ्चममीश्वरस्य वदनं कव्यापितेजोमयम् एतानि पञ्चवदनानि महेश्वरस्य ये कीर्तयन्ति मनुजाः सततं प्रभाते गच्छन्ति ते शिवपदं रुचिरैर्विमानैः क्रीडन्ति शङ्करगणैः सततं शिवाग्रे इत्युक्त्वा निरगात्ततो सुरसरे तेरात्तदान्दोलिरतैर्हारैस्तैरभुजगेश्वरप्रकलितैः रत्नाच्छसत्पादुकः कैलासेश्वरधाम सुन्दरमः नन्दैकसारास्पदं दृष्ट्वा लिङ्गवरं प्रदोषसमये सम्पूज्य पूजाभरैः श्रीविश्वेश्वर उग्र उग्रतनुजा रातिप्रिय शङ्कर श्रीकण्ठः खलु साद्रिपक्षदलनस् वाराडसङ्गः शिवः
प्राहोत्फुल्लसुरक्तपङ्कजलसद् वक्त्रो भवानीं हरः पश्येति प्रसभं मदीयमहिमा रम्भैकपूजाभरम् पश्येति प्रसभं मदीयमहिमा रम्भैकपूजाभरम्। ईश्वर उवाच प्रालेयाचलमिन्दुकुन्दधवलं गोच्चेरफेन प्रभं भस्माभ्यङ्गमनङ्गदेहदहन ज्वालावलीलोचनम् विष्णुब्रह्ममरुद्गणार्चितपदं ऋग्वेदनादोदयं वन्देऽहं सकलं कलङ्करहितं स्थाणोर्मुखं पश्चिमम् गौरं कुङ्कुमपङ्किलं सुतिलकं व्यापाण्डुगण्डस्थलं भुविक्षेपकटाक्षवीक्षणलसत् संस्रस्तकर्णोत्पलं स्निग्धं बिम्बफलाधरं प्रहसितं नीलालकालङ्कृतं वन्दे याजुषवेदनादजनकं वक्त्रं हरस्योत्तरम् बालार्काग्नितटेत्प्रदीप्तकनक मस्पर्धितेजोरुणं गम्भीरध्वनिसामवेदजनकं ताम्राधरं सुन्दरम् अर्धेन्द्युद्युतिलोलपिङ्गलजटा भारप्रबद्धोरगं वन्दे सिद्धसुरासुरेन्द्रनमितं पूर्वं मुखं शूलिनः कालाभ्रभ्रमराञ्जनद्युतिनिभं व्यावृत्तपिङ्गेक्षणं कर्णोद्भासितभोगिमस्तकमणि प्रोद्भिन्नदष्ट्राङ्कुरम् सर्पप्रोतकपालसूक्तिसकलं व्याकीर्णमाशेखरं वन्दे दक्षिणमीश्वरस्य वदनं चाधर्वणादोदयम् व्यक्ताव्यक्तनिरूपितं च परमं शुद्धांससत्त्वाधिकम् तस्मादुत्तरतत्त्वमक्षरमिदं ध्येयं सदा योगिभिः ओङ्कारादिसमस्त्रमन्त्रजनकं सूक्ष्मातिसूक्ष्मपरं ध्यायेत् पञ्चममीश्वरस्य वदनं कव्यापितेजोमयम् एतानि पञ्चवदनानि महेश्वरस्य ये कीर्तयन्ति मनुजाः सततं प्रभाते गच्छन्ति ते शिवपदं रुचिरैर्विमानैः क्रीडन्ति शङ्करगणैः सततं शिवाग्रे इत्युक्त्वा निरगात्ततो सुरसरे तेरात्तदान्दोलिरतैर्हारैस्तैरभुजगेश्वरप्रकलितैः रत्नाच्छसत्पादुकः कैलासेश्वरधाम सुन्दरमः नन्दैकसारास्पदं दृष्ट्वा लिङ्गवरं प्रदोषसमये सम्पूज्य पूजाभरैः श्रीविश्वेश्वर उग्र उग्रतनुजा रातिप्रिय शङ्कर श्रीकण्ठः खलु साद्रिपक्षदलनस्
वराडसङ्गः शिवः प्राहोत्फुल्लसुरक्तपङ्कजलसद् वक्त्रो भवानीं हरः पश्येति प्रसभं मदीयमहिमा रम्भैकपूजाभरम् पश्येति प्रसभं मदीयमहिमा रम्भैकपूजाभरम्। ईश्वर उवाच प्रालेयाचलमिन्दुकुन्दधवलं गोच्चेरफेन प्रभं भस्माभ्यङ्गमनङ्गदेहदहन ज्वालावलीलोचनम् विष्णुब्रह्ममरुद्गणार्चितपदं ऋग्वेदनादोदयं वन्देऽहं सकलं कलङ्करहितं स्थाणोर्मुखं पश्चिमं गौरं कुङ्कुमपङ्किलं सुतिलकं व्यापाण्डुगण्डस्थलं भुविक्षेपकटाक्षवीक्षणलसत् संस्रस्तकर्णोत्पलं स्निग्धं बिम्बफलाधरं प्रहसितं नीलालकालङ्कृतं वन्दे याजुषवेदनादजनकं वक्त्रं हरस्योत्तरम् बालार्काग्नितटेत्प्रदीप्तकनकमस्पर्धितेजोरुणं गम्भीरध्वनिसामवेदजनकं ताम्राधरं सुन्दरम् अर्धेन्दुद्युतिलोलपिङ्गलजटा भारप्रबद्धोरगम् वन्दे सिद्धसुरासुरेन्द्रनमितं पूर्वं मुखं शूलिनः कालाभ्रभ्रमराञ्जनद्युतिनिभं व्यावृत्तपिङ्गेक्षणं कर्णोद्भासितभोगिमस्तकमणि प्रोद्भिन्नदष्ट्राङ्कुरम् सर्पप्रोतकपालसूक्तिसकलं व्याकीर्णमाशेखरं वन्दे दक्षिणमीश्वरस्य वदनं चाधर्वणादोदयम् व्यक्ताव्यक्तनिरूपितं च परमं शुद्धांशसत्त्वाधिकम् तस्मादुत्तरतत्त्वमक्षरमिदं ध्येयं सदा योगिभिः ओङ्कारादिसमस्त्रमन्त्रजनकं सूक्ष्मातिसूक्ष्मपरं ध्यायेत् पञ्चममीश्वरस्य वदनं कव्यापितेजोमयम् एतानि पञ्चवदनानि महेश्वरस्य ये कीर्तयन्ति मनुजाः सततं प्रभाते गच्छन्ति ते शिवपदं रुचिरैर्विमानैः क्रीडन्ति शङ्करगणैः सततं शिवाग्रे इत्युक्त्वा निरगात्ततो सुरसरे तेरात्तदान्दोलिरतैर्हारैस्तैरभुजगेश्वरप्रकलितैः रत्नाच्छसत्पादुकः कैलासेश्वरधाम सुन्दरमः नन्दैकसारास्पदं दृष्ट्वा लिङ्गवरं प्रदोषसमये सम्पूज्य पूजाभरैः श्रीविश्वेश्वर उग्र उग्रतनुजा रातिप्रिय शङ्कर
श्रीकण्ठः खलु साद्रिपक्षदलनस्वराडसङ्गः शिवः प्राहोत्फुल्लसुरक्तपङ्कजलसद् वक्त्रो भवानीं हरः पश्येति प्रसभं मदीयमहिमा रम्भैकपूजाभरम् पश्येति प्रसभं मदीयमहिमा रम्भैकपूजाभरम्। ईश्वर उवाच प्रालेयाचलमिन्दुकुन्दधवलं गोच्चेरफेन प्रभं भस्माभ्यङ्गमनङ्गदेहदहन ज्वालावलीलोचनं विष्णुब्रह्ममरुद्गणार्चितपदं ऋग्वेदनादोदयं वन्देऽहं सकलं कलङ्करहितं स्थाणोर्मुखं पश्चिमं गौरं कुङ्कुमपङ्किलं सुतिलकं व्यापाण्डुगण्डस्थलं भुविक्षेपकटाक्षवीक्षणलसत् संस्रस्तकर्णोत्पलं स्निग्धं बिम्बफलाधरं प्रहसितं नीलालकालङ्कृतं वन्दे याजुषवेदनादजनकं वक्त्रं हरस्योत्तरम् बालार्काग्नितटेत्प्रदीप्तकनकमस्पर्धितेजोरुणं गम्भीरध्वनिसामवेदजनकं ताम्राधरं सुन्दरम् अर्धेन्दुद्युतिलोलपिङ्गलजटा भारप्रबद्धोरगं वन्दे सिद्धसुरासुरेन्द्रनमितं पूर्वं मुखं शूलिनः कालाभ्रभ्रमराञ्जनद्युतिनिभं व्यावृत्तपिङ्गेक्षणं कर्णोद्भासितभोगिमस्तकमणि प्रोद्भिन्नदष्ट्राङ्कुरं सर्पप्रोतकपालसूक्तिसकलं व्याकीर्णमाशेखरं वन्दे दक्षिणमीश्वरस्य वदनं चाधर्वणादोदयम् व्यक्ताव्यक्तनिरूपितं च परमं शुद्धांशसत्त्वाधिकं तस्मादुत्तरतत्त्वमक्षरमिदं ध्येयं सदा योगिभिः ओङ्कारादिसमस्त्रमन्त्रजनकं सूक्ष्मातिसूक्ष्मपरं ध्यायेत् पञ्चममीश्वरस्य वदनं कव्यापितेजोमयम् एतानि पञ्चवदनानि महेश्वरस्य ये कीर्तयन्ति मनुजाः सततं प्रभाते गच्छन्ति ते शिवपदं रुचिरैर्विमानैः क्रीडन्ति शङ्करगणैः सततं शिवाग्रे इत्युक्त्वा निरगात्ततो सुरसरे तेरात्तदान्दोलिरतैर्हारैस्तैरभुजगेश्वरप्रकलितैः रत्नाच्छसत्पादुकः कैलासेश्वरधाम सुन्दरमः नन्दैकसारास्पदं दृष्ट्वा लिङ्गवरं प्रदोषसमये सम्पूज्य पूजाभरैः श्रीविश्वेश्वर उग्र उग्रतनुजा
रतिप्रियः शङ्करः श्रीकण्ठः खलु साद्रिपक्षदलनः वराडसङ्गः शिवः प्राहोत्फुल्लसुरक्तपङ्कजलसद् वक्त्रो भवानीं हरः पश्येति प्रसभं मदीयमहिमा रम्भैकपूजाभरम् पश्येति प्रसभं मदीयमहिमा रम्भैकपूजाभरम्। ईश्वर उवाच प्रालेयाचलमिन्दुकुन्दधवलं गोच्चेरफेन प्रभं भस्माभ्यङ्गमनङ्गदेहदहन ज्वालावलीलोचनम् विष्णुब्रह्ममरुद्गणार्चितपदं ऋग्वेदनादोदयं वन्देऽहं सकलं कलङ्करहितं स्थाणोर्मुखं पश्चिमम् गौरं कुङ्कुमपङ्किलं सुतिलकं व्यापाण्डुगण्डस्थलं भुविक्षेपकटाक्षवीक्षणलसत् संस्रस्तकर्णोत्पलं स्निग्धं बिम्बफलाधरं प्रहसितं नीलालकालङ्कृतं वन्दे याजुषवेदनादजनकं वक्त्रं हरस्योत्तरम् बालार्काग्नितटेत्प्रदीप्तकनक मस्पर्धितेजोरुणं गम्भीरध्वनिसामवेदजनकं ताम्राधरं सुन्दरम् अर्धेन्द्युद्युतिलोलपिङ्गलजटा भारप्रबद्धोरगं वन्दे सिद्धसुरासुरेन्द्रनमितं पूर्वं मुखं शूलिनः कालाभ्रभ्रमराञ्जनद्युतिनिभं व्यावृत्तपिङ्गेक्षणं कर्णोद्भासितभोगिमस्तकमणि प्रोद्भिन्नदष्ट्राङ्कुरम् सर्पप्रोतकपालसूक्तिसकलं व्याकीर्णमाशेखरं वन्दे दक्षिणमीश्वरस्य वदनं चाधर्वणादोदयम् व्यक्ताव्यक्तनिरूपितं च परमं शुद्धांशसत्त्वाधिकम् तस्मादुत्तरतत्त्वमक्षरमिदं ध्येयं सदा योगिभिः ओङ्कारादिसमस्त्रमन्त्रजनकं सूक्ष्मातिसूक्ष्मपरं ध्यायेत् पञ्चममीश्वरस्य वदनं कव्यापितेजोमयम् एतानि पञ्चवदनानि महेश्वरस्य ये कीर्तयन्ति मनुजाः सततं प्रभाते गच्छन्ति ते शिवपदं रुचिरैर्विमानैः क्रीडन्ति शङ्करगणैः सततं शिवाग्रे इत्युक्त्वा निरगात्ततो सुरसरे तेरात्तदान्दोलिरतैर्हारैस्तैरभुजगेश्वरप्रकलितैः रत्नाच्छसत्पादुकः कैलासेश्वरधाम सुन्दरमः नन्दैकसारास्पदं दृष्ट्वा लिङ्गवरं प्रदोषसमये सम्पूज्य पूजाभरैः
श्रीविश्वेश्वर उग्र उग्रतनुजा रातिप्रिय शङ्कर श्रीकण्ठः खलु साद्रिपक्षदलनस् वाराडसङ्गः शिवः प्राहोत्फुल्लसुरक्तपङ्कजलसद् वक्त्रो भवानीं हरः पश्येति प्रसभं मदीयमहिमा रम्भैकपूजाभरम् पश्येति प्रसभं मदीयमहिमा रम्भैकपूजाभरम्। ईश्वर उवाच प्रालेयाचलमिन्दुकुन्दधवलं गोच्चेरफेन प्रभं भस्माभ्यङ्गमनङ्गदेहदहन ज्वालावलीलोचनम् विष्णुब्रह्ममरुद्गणार्चितपदं ऋग्वेदनादोदयम् वन्देऽहं सकलं कलङ्करहितं स्थाणोर्मुखं पश्चिमम् गौरं कुङ्कुमपङ्किलं सुतिलकं व्यापाण्डुगण्डस्थलं भुविक्षेपकटाक्षवीक्षणलसत् संस्रस्तकर्णोत्पलं स्निग्धं बिम्बफलाधरं प्रहसितं नीलालकालङ्कृतं वन्दे याजुषवेदनादजनकं वक्त्रं हरस्योत्तरम् बालार्काग्नितटेत्प्रदीप्तकनक मस्पर्धितेजोरुणं गम्भीरध्वनिसामवेदजनकं ताम्राधरं सुन्दरम् अर्धेन्दुद्युतिलोलपिङ्गलजटा भारप्रबद्धोरगं वन्दे सिद्धसुरासुरेन्द्रनमितं पूर्वं मुखं शूलिनः कालाभ्रभ्रमराञ्जनद्युतिनिभं व्यावृत्तपिङ्गेक्षणं कर्णोद्भासितभोगिमस्तकमणि प्रोद्भिन्नदष्ट्राङ्कुरम् सर्पप्रोतकपालसूक्तिसकलं व्याकीर्णमाशेखरं वन्दे दक्षिणमीश्वरस्य वदनं चाधर्वणादोदयम् व्यक्ताव्यक्तनिरूपितं च परमं शुद्धांससत्त्वाधिकम् तस्मादुत्तरतत्त्वमक्षरमिदं ध्येयं सदा योगिभिः ओङ्कारादिसमस्त्रमन्त्रजनकं सूक्ष्मातिसूक्ष्मपरं ध्यायेत् पञ्चममीश्वरस्य वदनं कव्यापितेजोमयम् एतानि पञ्चवदनानि महेश्वरस्य ये कीर्तयन्ति मनुजाः सततं प्रभाते गच्छन्ति ते शिवपदं रुचिरैर्विमानैः क्रीडन्ति शङ्करगणैः सततं शिवाग्रे इत्युक्त्वा निरगात्ततो सुरसरे तीरात्तदान्दोलिरतैर्हारैस्तैरभुजगेश्वरप्रकलितैः रत्नाच्छसत्पादुकः कैलासेश्वरधाम सुन्दरमः नन्दैकसारास्पदं दृष्ट्वा लिङ्गवरं प्रदोषसमये
सम्पूज्य पूजाभरैः। श्रीविश्वेश्वर उग्र उग्रतनुजा रतिप्रिय शङ्कर श्रीकण्ठः खलु साद्रिपक्षदलनस् वराडसङ्गः शिवः प्राहोत्फुल्लसुरक्तपङ्कजलसद् वक्त्रो भवानीं हरः। पश्येति प्रसभं मदीयमहिमा रम्भैकपूजाभरम्। पश्येति प्रसभं मदीयमहिमा रम्भैकपूजाभरम्। ईश्वर उवाच प्रालेयाचलमिन्दुकुन्दधवलं गोच्चेरफेन प्रभं भस्माभ्यङ्गमनङ्गदेहदहन ज्वालावलीलोचनम्। विष्णुब्रह्ममरुद्गणार्चितपदं ऋग्वेदनादोदयम्। वन्देऽहं सकलं कलङ्करहितं स्थाणोर्मुखं पश्चिमम्। गौरं कुङ्कुमपङ्किलं सुतिलकं व्यापाण्डुगण्डस्थलं। भुविक्षेपकटाक्षवीक्षणलसत् संस्रस्तकर्णोत्पलं। स्निग्धं बिम्बफलाधरं प्रहसितं नीलालकालङ्कृतं। वन्दे याजुषवेदनादजनकं वक्त्रं हरस्योत्तरम्। बालार्काग्नितटित्प्रदीप्तकनक मस्पर्धितेजोरुणं। गम्भीरध्वनिसामवेदजनकं ताम्राधरं सुन्दरम्। अर्धेन्दुद्युतिलोलपिङ्गलजटा भारप्रबद्धोरगं। वन्दे सिद्धसुरासुरेन्द्रनमितं पूर्वं मुखं शूलिनः। कालाभ्रभ्रमराञ्जनद्युतिनिभं व्यावृत्तपिङ्गेक्षणम्। कर्णोद्भासितभोगिमस्तकमणि प्रोद्भिन्नदष्ट्राङ्कुरम्। सर्पप्रोतकपालसूक्तिसकलं व्याकीर्णमाशेखरम्। वन्दे दक्षिणमीश्वरस्य वदनं चाधर्वणादोदयम्। व्यक्ताव्यक्तनिरूपितं च परमं शुद्धांशसत्त्वाधिकम्। तस्मादुत्तरतत्त्वमक्षरमिदं ध्येयं सदा योगिभिः। ओङ्कारादिसमस्त्रमन्त्रजनकं सूक्ष्मातिसूक्ष्मपरं। ध्यायेत् पञ्चममीश्वरस्य वदनं कव्यापितेजोमयम्। एतानि पञ्चवदनानि महेश्वरस्य ये कीर्तयन्ति मनुजाः सततं प्रभाते। गच्छन्ति ते शिवपदं रुचिरैर्विमानैः क्रीडन्ति शङ्करगणैः सततं शिवाग्रे। इत्युक्त्वा निरगात्ततोऽसुरसरे तेरात्तदान्दोलिरतैर्हारैस्तैरभुजगेश्वरप्रकलितैः रत्नाच्छसत्पादुकः। कैलासेश्वरधाम सुन्दरमः नन्दैकसारास्पदं।
दृष्ट्वा लिङ्गवरं प्रदोषसमये सम्पूज्य पूजाभरैः श्रीविश्वेश्वर उग्र उग्रतनुजा रतिप्रिय शङ्कर श्रीकण्ठः खलु साद्रिपक्षदलनस् वराडसङ्गः शिवः प्राहोत्फुल्लसुरक्तपङ्कजलसद् वक्त्रो भवानीं हरः पश्येति प्रसभं मदीयमहिमा रम्भैकपूजाभरम् पश्येति प्रसभं मदीयमहिमा रम्भैकपूजाभरम् शिवरहस्यान्तर्गते माहेश्वराख्ये कैलासेश्वर प्रदोष पूजा वर्णनम। जय जय सांब सदा शिवार्पणमस्तु। प्रदोष के दिन इस स्तुति को श्रवण करने से सभी प्रकार के उपद्रव शांत होते हैं। आप पाठ को अवश्य श्रवण करें। इसी प्रकार के वीडियो देखने के लिए चैनल को सब्सक्राइब करें, वीडियो शेयर करें, लाइक करें। हर हर महादेव।